कर्पूरगौरं करुणावतारं संसारसारं बुद्ध्येन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। मन्दारमाला कलितालकार्ये कपालमालाङ्कितसुन्दराय दिगम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय। खालीं लोटांगण मंदिर चरण डोळ्यानं पाहिलं रूप तुझे प्रेमे आलिंगन आनंदे पूजिन भावे ओवाय नमणे नमः। त्वमेव माता पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृति स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं भूमिकावल्लभं जानकीनायकं रामचन्द्रं भजे। हरे राम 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 हरे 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 कृष्ण हरे